म्यै नमः ॐ दण्डनाथायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्ताय नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्तायै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासे ॐ ज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेना आज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्ताय नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेनायै नमः ॐ आ चक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ यसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्ताय नमः ॐ महासेना आज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासे आज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्तायै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवाय नमः ॐ वार्ताय नमः ॐ महासेना आज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेन आज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेना आज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेनाय ज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्तायै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ रिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाधायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्तायै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः पञ्चम्यै नमः ॐ दण्डनाधायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्ताय नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ चण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्तायै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ हरिज्ञै नमः समाप्तम्,